नेहा। तर्हि ओम नेहा कृपया प्रार्थनया वर्गस्य आरम्भं करोतु। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तौ वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितम्। अस्तु। पुनः एकवारं सर्वेभ्यः अत्र अस्माकं पञ्चतन्त्र कथा विवरणे स्वागतम्। उत्तरोत्तरं कथाः बहु रुचिकराः भवन्ति। एवमेवम् इदानीं वयं मित्रभेदस्य अन्तिमचरणं प्रति गच्छन्तः स्मः। एतेन किञ्चित् मित्रभेदः इति विषयः चलति। मधुकर भवान् इदानीं को हस्तस्ति किञ्चित् ध्वनिविषये पश्य। कुत्रचित् चायनिर्माणं प्रचलति। अस्तु। इदानीं ध्वनिर्न आगच्छति। अस्तु। इदानीम् अस्माकं कथा अस्ति यदा सञ्जीवक पिङ्गलकयोः मैत्रीविश्लेषणाय प्रयतमानः अस्ति दमनको नाम शृगालः। तर्हि इदानीं पिङ्गलकं दमनकः एकान्ते प्राप्तवान्। तदा सः तस्य मनसि विरोधभावनाम् उत्पादयितुं कस्य उपरि सञ्जीवकस्य उपरि विरोधभावनाम् उत्पादयितुं तस्य प्रयत्नः प्रचलति। तर्हि तस्मिन् सन्दर्भे कथं सः तस्य मनसि विषारोपं करोति इति तत्र चलति इदानीं। तदा सः इतः पूर्वम् एकां कथाम् उक्तवान्। तदनन्तरम् इदानीं वदति तत्र न हि अविज्ञातशीलस्य प्रदातव्यप्रतिश्रयः मत्कुणस्य च दोषेण हता मन्दविसर्पिणी इति एक कथायाः तत्र आरम्भः जातः गतसप्ताहे। मन्दविसर्पिणी मत्कुणकथा इति अस्ति कस्मिंश्चित् महीपतेः कस्मिंश्चित् स्थाने मनोरमं शयनस्थानं। केवलं पठामि कारणम् एतत् सर्वं गतसप्ताहे अस्माभिः चिन्तितमासीत्। तत्र शुक्लधर पटयुगल मध्य संस्थिता मन्दविसर्पिणी नाम श्वेता यूका प्रतिवसति स्म। तद् श्वेतवर्णस्य एका लैस् इति तद्दिने अहम् उक्तवान्। यदा शिरसि भवति तद्भवति वसति स्म। तस्याः नाम अस्ति मन्दविसर्पिणी इति तस्याः नाम। सा च तस्य महीपतेः किं सा च तस्य रक्तम् आस्वादयन्ती तत्र सुखेन तत्र कालं यापयति स्म। सुखेन कालं यापयति स्म। तत्र सुखेन कालं नयमाना तिष्ठति। अन्येभ्यश्च तत्र शयने कश्चित् तत्र भ्राम्यन् अग्निमुखो नाम मत्कुणः समायातः। एतावत्पर्यन्तम् अस्माकं कथा अभवत्। अर्थात् तत्र तस्मिन्नेव स्थाने कश्चन मत्कुणः इति बग् इति यदुच्यते तत् कश्चन मत्कुणः तत्र आगतः। सः कथञ्चित् भ्रमणं कृत्वा भ्राम्यन् इति एवं वाण्डरिङ्ग् एवं कृत्वा तत्र आगतः समायातः। इदानीं तत्र तयोः संवादः आरब्धः। अथ तं दृष्ट्वा सा विषण्णवदना प्रोपाच। सा बहु दुःखिता जाता एतम् अग्निमुखं दृष्ट्वा। किमर्थमिति
सा उक्तवती, भो अग्निमुख, कुतस्त्वम् अत्र अनुचितस्थाने समायातः? भवान् किमर्थम् अत्र अनुचितस्थानं प्रति आगतवान्? तद् यावत् न कश्चित् पश्यति तावत् शीघ्रं गम्यताम् इति। अरे शीघ्रं यः कोऽपि पश्यति ततः पूर्वं भवान् इतः निर्गच्छतु, शीघ्रमेव इतः गच्छतु इति। एतत् श्रुत्वा सः मत्कुणः उक्तवान्, सः आह, तस्य नाम अस्ति अग्निमुखः, मत्कुणस्य नाम अस्ति अग्निमुखः। अग्निमुखः उक्तवान्, सः आह, भगवती गृहमागतस्य असाधोरपि न एतद् युज्यते वक्तुम्। अरे कोऽपि गृहमागच्छति, गृहमागतः जनः साधुः मास्तु, सः असाधु अस्ति चेदपि किं न एतद् युज्यते वक्तुम्। एवं न वक्तव्यं शीघ्रं गच्छतु इति। इतः कोऽपि पश्यति शीघ्रं गच्छतु इति न वक्तव्यं। कोऽपि गृहमागतः खलु, सः असाधु वा भवतु। उक्तं च, इदानीं लोकव्यवहारं वदति। लोकव्यवहारे कथमस्ति? उक्तं च कथं वक्तव्यं? ये ह्यागच्छ समाश्वस आसनमिदं कस्माच्चिरात् दृश्यसे, का वार्ता न्वति दुर्लभो असि, कुशलं प्रीतोऽस्मि ते दर्शनात्। एवं नीच जनेऽपि युज्यति गृहं प्राप्ते सतां सर्वदा, धर्मोऽयं गृहमेधिनां निगतित स्मार्तैर्लघु स्वर्गतः इति। अर्थात् एवमस्ति लोके व्यवहारे। यदि कोऽपि गृहम् आगच्छति तर्हि कथं वक्तव्यं? गृहं कोऽपि आगच्छति, साधु वा असाधु वा भवतु, एहि आगच्छ, कथं वक्तव्यम्? अरे आगच्छतु आगच्छतु इति सन्तोषेण स्वीकर्तव्यम्। एहि आगच्छ, आगच्छतु आगच्छतु, समाश्वस, समाश्वसतु, विश्रान्तिं करोतु। अनन्तरं किं वक्तव्यम्? आसनमिदम्, अरे भवतः कृते एतद् आसनम्, उपविशतु, आसनमिदमिति अत्र उपविशतु। कस्माच्चिरात् दृश्यसे, अरे बहुदिनानन्तरं भवन्तं पश्यामि। ह्यः दृष्टं चेदपि एवं वक्तव्यम्। अरे बहुदिनानन्तरं भवन्तं पश्यामि, कुत्र आसीत्, का वार्ता, भवतां का वार्ता इति। अर्थात् भवान् कुत्र आसीत्, बहुकालानन्तरं भवता दर्शनं जातं। भवान् पुनः किं पृच्छति? न्वति दुर्लभोऽसि भवान्। अरे भवान् तु इदानीं बहु बहु अति अति दुर्लभः, अति किं भवति, दुर्बलः जातः, क्षीणितः जातः, कृशः जातः खलु। एवं किमर्थम् इत्यादि। कुशलं प्रीतोऽस्मि ते, अपि कुशलं, भवान् कुशली अस्ति खलु। प्रीतोऽस्मि ते दर्शनात्, भवन्तं दृष्ट्वा अहं बहु प्रमुदितः अस्मि। भवतः दर्शनेन अहम् अत्यन्तं सन्तुष्टः अस्मि। एवं नीचजनेऽपि युज्यति गृहं प्राप्ते सतां सर्वदा। एवं नीचजनेऽपि इत्येवं किं करणीयं? नीचजनेऽपि एवं करणीयमस्ति। अर्थात् एवं नीचजने अपि युज्यति, गृहं प्राप्ते नीचजनेऽपि युज्यति सतां सर्वदा। सज्जनानाम् एवं स्वभावः भवति। एतदेवमेव करणीयं। यदि कोऽपि वा भवतु गृहम् आगच्छति, तेन सह एवमेव वक्तव्यं भवति। सः नीचः वा भवतु, नीचजनः गृहम् आगच्छति चेदपि सत्पुरुषाः तान् एतादृशकुशलप्रश्नादिभिः सर्वदा किं करणीयं? सन्तोषयन्ति। धर्मोऽयं गृहमेधिनाम्, अरे गृहस्थानाम् एष धर्मः। गृहमेधिनां धर्मोऽयं निगदितः स्मार्तैः, स्मृतिकारैः निगदितः। स्मृतिकारैः, स्मार्तैः इत्युक्ते स्मृतिकारैः एष विषयः उक्तः। तेन किं भवति? लघु स्वर्गतः इति। एवं करोति चेत् किं भवति? एतत् गृहस्थानां धर्मः, यस्य आचरणेन ते लघुः स्वर्गतः भवति। अर्थात् एतद् आचरणं किं भवति? स्वर्गप्राप्तिकारणं भवति। अर्थात् ते शीघ्रमेव स्वर्गं प्राप्नुवन्ति इति स्मृतिकाराः उक्तवन्तः। एवं कुशलप्रश्नादिकं करणीयं, न तु यदा आगमनकाले एव भवान् गच्छतु इति न वक्तव्यम् इति अस्ति। अर्थात् तदेव एके आगच्छ इत्यादि कुशलप्रश्नाः करणीयाः। अनन्तरम् इदानीम् अपरं मया अनेकमानुषाणाम् अनेकविधानि रुधिराणि
आस्वादितानि आहारदोषात् कटु तिक्त कषाय अम्ल रसास्वादानि मानवाः भिन्न भिन्न भोजनं कुर्वन्ति तस्य अनुसारम् एतत् एतत् सत्यमस्ति वा न वा इति अहं न जानामि परन्तु पञ्चतन्त्रे वदति आहारविशेषानुगुणं रक्तस्य रुचिरपि भिन्ना भवति इति तस्मात् अहं भिन्न भिन्न मानुषाणां भिन्न भिन्न रुचि रक्तम् अहं पीतवान् अस्मि तदेव मया अनेक मानुषाणाम् अनेकविधानि रुधिराणि भिन्न भिन्न यदा कदाचित् यः डयाबेटिक् भवति तस्य रक्तं कदाचित् मधुरं स्यात् वयं न जानीमः अनेकविधानि रुधिराणि आस्वादितानि किम् आहारदोषात् आहारस्य दोषानुसारम् अथवा आहार एतदनुसारं किमस्ति यदा यदा तेन कारणेन कटु तिक्त कषाय अम्ल रसास्वादानि एतादृश प्रकारेण तेषां कटु तिक्त इत्यादि सर्वम् अहं यथेष्टं रक्तानि मया पीतानि न च मया कदाचित् मधुररक्तं समास्वादितम् अरे एतावत् पर्यन्तम् अहं जीवने मधुरं रक्तं तु न पीतवान् इदानीं पर्यन्तं तद्वदति कटु तिक्त अम्ल सर्वम् अहं पीतवान् परन्तु इदानीं पर्यन्तं मम मधुररक्तस्य आस्वादनं न अभवत् न समास्वादितम् तद् यदि त्वं प्रसादं करोषि तदस्य नृपतेः विविध व्यञ्जनात् विविध व्यञ्जन अन्नपान किमस्ति विविध व्यञ्जन अन्नपान चोष्य लेह्य स्वादु आहारवशात् शरीरे यन्मिष्टं रक्तं सञ्जातं तदास्वादेन सौख्यं सम्पादयामि जिह्वायाः इति तत्र किमस्ति यदि भवती अङ्गीकरोति त्वं प्रसादं करोषि यदि भवती प्रसन्ना भवति तदस्य नृपतेः कीदृशं रक्तं विविध व्यञ्जन अन्नपान चोष्य लेह्य स्वादु आहारवशात् विविध व्यञ्जनं भवति तत्र भोजने भिन्न भिन्न प्रकारस्य व्यञ्जनानि भवन्ति अन्नपानादिकं भवति भिन्न भिन्न पुनः चोष्यमिति यद् चोष्यमिति तत्र वयं जानीमः चतुर्विध आहाराः भवन्ति किं किं भवति तत्र खाद्यं पेयं चोष्यं लेह्यम् इति पचाम्यन्नं चतुर्विधम् इति भगवद्गीतायाः 15 अध्याये अस्ति अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रयेत प्राणापान समानेन पचाम्यन्नं चतुर्विधम् इति तत्र अस्ति तर्हि तत्र एतदस्ति सर्वम् अर्थात् किं किम् अस्ति खाद्यं खादति यत् पेयं यत् पिबति चूष्यम् इति यद् वयं वदामः शिग्रुदण्डः यदा चूष्यं भवति शिग्रुदण्डः इति ड्रम् स्टिक् तद् वयं कथं स्वीकुर्मः भोजने तद् चोष्यं भवति चूषयति तद् चोष्यम् इति उच्यते तदनन्तरं पुनः तत्र यदा एतदपि अस्ति किम् अपरम् एकमस्ति चूष्यं तदनन्तरं पुनः अन्तिमं तत्र अस्ति लेह्यम् इति पायसादिकं यदा श्रीखण्ड इत्यादिकं भवति खलु यद् रसायनादिकं यद् लेह्यं भवति यदा जिह्वायां लेपयति तदा रुचिः भवति यदा वयं यदा श्रीखण्डं स्वीकृत्य चर्वणं कृत्वा वयं न खादामः तद् लेह्यं भवति तर्हि एवम् एकैकस्य एकैकः प्रकारः अस्ति भोजनस्य यदा परन्तु इदानीं कोऽपि प्रकारः नास्ति सर्वेषां कालः समयः एव नास्ति इति स्थित्वा औषधमिव भोजनं कृत्वा गच्छन्ति धावन्ति परन्तु एतदेव आस्वादनप्रकारः पेयं लेह्यं चोष्यम् अनन्तरं खाद्यम् इति तर्हि अत्र राजा चोष्यमपि अस्ति लेह्यमपि अस्ति तत्र स्वादु आहारवशात् उत्तमरुचिकर आहारवशात् अस्य शरीरे यन्मिष्टं रक्तं सञ्जातं स्यात् अर्थात् तस्य रक्तम् इदानीं मधुरमेव स्यात् तद् आस्वादनेन सौख्यं सम्पादयामि तस्य रक्तस्य ईषद् आस्वादनेन अहम् आनन्दम् अनुभविष्यामि सौख्यम् अनुभविष्यामि कस्य जिह्वायाः मम जिह्वायाः सौख्यं भवति एतावत् पर्यन्तम् अहं विविध प्रकारस्य मानवानां कट्ु अम्ल तिक्त रसादि युक्त रुधिरं पीत्वा ममैव इदानीं जामिदा जाता तर्हि किञ्चित् मधुरं रक्तं पातुम् अहम् अत्र आगतवान् अस्मि यदि भवती अङ्गीकरोति भवती मयि प्रसादं करोति चेत्
उक्तं च रङ्गस्य नृपतेर्वापि जिह्वा सौख्यं समं स्मृतं तन्मात्रं च स्मृतं सारं तन्मात्रं च स्मृतं सारं यदर्थं यतते जनः। अरे एवमस्ति किम् उक्तमस्ति रङ्गस्य रङ्गः रङ्गस्य रङ्गः नाम दरिद्रः रङ्गो नाम दरिद्रः रङ्गस्य दरिद्रस्य अनन्तरं नृपतेः वापि एवमस्ति दरिद्रः वा भवतु राजा वा भवतु जिह्वा सौख्यं समं स्मृतम्। अरे सर्वस्यापि जिह्वा सौख्यं तु समानमेव दरिद्रः वा भवतु राजा वा भवतु यदा आहारस्य रुचिः भोजनस्य रुचिः जिह्वा सौख्यं समानमेव भवति। तन्मात्रं च स्मृतं सारं यदर्थं यतते जनः तदर्थमेव जनाः तदेव वस्तुतः सारभूतं तन्मात्रं च स्मृतं सारं तदर्थं यतते जनः। अरे भोजनार्थमेव जनाः यत्नं कुर्वन्ति भोजनं यदि प्राप्नोति तदनन्तरम् अन्यकार्याणि भवन्ति यावत् पर्यन्तं बुभुक्षा न निवारिता भवति तावत् पर्यन्तं किमपि न स्फुरति। तस्मात् सारमात्रं किमस्ति सारमात्रं तदेव अस्ति जिह्वा सौख्यं जिह्वा सौख्यानन्तरमेव किं भवति अन्य सर्वं भवति। तस्मात् यदर्थं यतते जनः तस्मात् तदर्थं किमर्थं जिह्वा सौख्यार्थमेव जनाः प्रयत्नं कुर्वन्ति अन्यथा न भवति। पुनः यद्येवं न भवेद् लोके कर्म जिह्वा प्रदुष्टितं तत्र एवमस्ति यद्येवं न भवेद् लोके कर्म जिह्वा प्रदुष्टितं तन्न भृत्यो भवेत् कश्चित् कस्यचित् वशगोऽथवा तदपि अस्ति। अर्थात् यदि अस्मिन् लोके जिह्वा सौख्यप्रदायकं तत्र किमस्ति यद्येवं न भवेद् लोके कर्म जिह्वा प्रदुष्टितम् अस्मिन् लोके जिह्वा सौख्यप्रदायकं कार्यं यदि न स्यात् तदेव यदि एवं जिह्वा प्रदुष्टितं कर्म न भवेद् लोके अर्थात लोके जिह्वा प्रदुष्टितं कार्यं यदि न भवेत् अर्थात येन कार्येण जिह्वा सौख्यं सम्पादयितुं न शक्यते तादृशं कार्यं तर्हि किं भवति तत्र भृत्यो तन्न तत्र स्यात् एकनिमिषम् तत्र स्यात् तन्न भृत्यो भवेत् किञ्चित् तन्न भृत्यो भवेत् किञ्चित् अस्य तन्न भृत्यो भवेत् कश्चित् कस्यचित् वशगोऽथवा अर्थात कोऽपि कस्यापि भृत्यः न भवति यदि यदि तत्र जिह्वा प्रदुष्टितं लोके नास्ति यदि येन जिह्वा सौख्यं सम्पादयितुं न शक्यते चेत् कोऽपि वा भवतु जनः अन्यस्य कस्यचित् सेवकः वा वशीवर्ती वा न भवेत् वशको अथवा सेवको वा न भवेत्। जनाः किमर्थं वशकाः भवन्ति वशीवर्तिनः भवन्ति जनाः कृतमर्थं सेवकाः भवन्ति सेवनं करोति चेत् धनं प्राप्नोति चेत् जिह्वा सौख्यं भवति। यदि तादृशधनेन जिह्वा सौख्यं न प्राप्नोति तर्हि कोऽपि कस्यापि सेवकः न भवति कोऽपि वशीवर्ती न भवति। एवमस्ति यदसत्यं वदेन्मर्त्यो यद्वा सेव्यं च सेवते यद्गच्छति विदेशं च तत्सर्वमुदरार्थतः। अरे एवमस्ति मनुष्यः कदाचित् असत्यं वदति यदसत्यं वदेत् मर्त्यो यत् कदाचित् सेवितुम् अयोग्यमपि सेवेत कदाचित् विदेशं गच्छेत् एतत् सर्वं किमर्थं सर्वम् एकमेव कार्यं किम् उदरार्थतः उदरस्य निमित्तम् एतत् सर्वं कुर्वन्ति। असत्यं वदति कदाचित् असेव्यं च सेवते कदाचित् विदेशं गच्छति स्वदेशं त्यक्त्वा गच्छति विदेशं प्रति तत्र वदति खलु तत्र स्वदेशं गत्वा कदा गन्तव्यं भवति उदरनिमित्तमेव गन्तव्यं भवति तत्सर्वम् उदरार्थतः सर्वम् उदरार्थमेव तत्सर्वं लोके चलति। तर्हि एषः मक्कुणः किं वदति अहमपि तत्सर्वं त्यक्त्वा इदानीम् एतावत् पर्यन्तं किमर्थम् आगतवान् उदरनिमित्तं
जिह्वासौख्यनिमित्तम् आगतवान् अस्मि अहं। तन्मया गृहागतेन बुभुक्षया अपीड्यमानेन तद् मम अहं बुभुक्षया पीड्यमानेन त्वत्सकाशात् भोजनम् अर्थनीयम् तन्न त्वयैकान्यास्य भूपतेः रक्तभोजनं कर्तुं युज्यते इति पृच्छति सः। अरे पश्यतु, तदर्थं मया अहं भवत्याः गृहम् आगतवान् अस्मि। तन्मया गृहागतेन बुभुक्षया पीड्यमानेन स्वसकाशात् भोजनम् अर्थनीयम्। अर्थात् एवमस्ति, इदानीं मम बुभुक्षा अस्ति, अहं बुभुक्षया पीडितः अस्मि, अतः मया भवत्याः सकाशात् इदानीं भोजनं याचनीयम् आपतितम्। पश्यतु, तो सकाशात् इदानीं भोजनम् अर्थनीयम् अभवत्। तन्न त्वया एकाकिन्या अस्य भूपतेः रक्तभोजनं कर्तुं युज्यते। इदानीं पश्यतु, अहम् आगत्य यदि तद् न युज्यते, यदि अहं बुभुक्षितः इदानीम् अत्र अस्मि, भवती स्वयं यदि तस्य रक्तं स्वयं पिबति, अनन्तरं भवती एकाकिनी एव अस्य राज्ञः रक्तं पिबति यत् तन्न युज्यते, तन्न युज्यते त्वया एकाकिन्या अस्य भूपतेः रक्तभोजनं कर्तुं न युज्यते, तन्न कर्तुं युज्यते। अर्थात् तद् योग्यं नास्ति, कारणम् अहं पीडितः अस्मि। तत् श्रुत्वा इदानीम् एतत् श्रुत्वा मन्दविसर्पिणी आह। इदानीं सः बहु बहु प्रमाणम् उक्तवान्, इदानीम् एवं न करणीयं तन्न करणीयम् इत्यादिकम्। एतत् सर्वं श्रुत्वा सा मन्दविसर्पिणी नाम यूका एवम् उक्तवती, भो मक्कुण, अहम् अस्य नृपतेः निद्रावशं गतस्य किं करोति, रक्तम् आस्वादयामि। अरे अहं राजा यदा जागृतः भवति तदा रक्तं न पिबामि, अहं कदा रक्तं पिबामि? अहम् अस्य नृपतेः निद्रावशं गतस्य नृपतेः, यदा राजा आगच्छति नृपति अनन्तरं निद्रां करोति, निद्राकाले अहं गत्वा रक्तम् आस्वादयामि। पुनः त्वम् अग्निमुखः चपलः च। अरे भवान् अग्निमुखः मक्कुणः, भवान् चपलः अस्ति, तद् यदि सः वदति, सः भवान् तु चपलः अस्ति, तेन तद् यदि मया सह रक्तपानं करोषि तत्तिष्ठ, अभीष्टतरं रक्तम् आस्वादय। परन्तु एक कंडीशनल भवति। सः किं कंडीशन भवति, भवान् यदा अहं वदामि तदा राज्ञः रक्तं पिबेत्, तावत् पर्यन्तं यदि भवान् तद् अङ्गीकरोति चेत् मया सह तिष्ठतु, अहं भवते रक्तम् आस्वादयिष्यामि इति वदति सः। तद् यदि मया सह रक्तपानं करोषि तत्तिष्ठ, अभीष्टतरं रक्तम् आस्वादय। अर्थात् भवान् चपलः अस्ति, भवान् अग्निमुखः तीक्ष्णमुखः चपलः अपि, अतः मया सह एव रक्तं पिबति चेत् अत्र तिष्ठतु, यथेष्टं रक्तं पिबतु इति सा एक कंडीशन स्थापयति। एतत् श्रुत्वा मक्कुणः किं वदति, सः अब्रवीत्, भगवती एवं करिष्यामि, किं यावत् त्वं न आस्वादयसि प्रथमं नृपरक्तं तावन् मम किम् अस्ति, एवं करिष्यामि यावत् त्वं न आस्वादयसि प्रथमं नृपरक्तं तावत् मम देवगुरुकृतः शपथः स्यात्, यदि तदा आस्वादयामि इति। सः कस्य नाम्ना शपथं करोति इति पश्यतु। मक्कुणः वदति, किं भवति भगवती ये पूज्ये, अहं भवती यद् वदति एवं करिष्यामि, यावत् त्वं न आस्वादयसि, भवती यावत् पर्यन्तं रक्तं न पिबति प्रथमं नृपरक्तं तावत् पर्यन्तं मम अहं भगवतः नाम्नि शपथं करोमि, अहमपि न पिबामि। देवगुरुकृतः शपथः इत्युक्ते भगवतः नाम्ना अनन्तरं गुरोः नाम्ना च इति देवगुरुकृतः शपथः, देवस्य नाम्ना गुरोः नाम्ना इति उभयदापि सः शपथं करोति, भगवतः नाम्ना अनन्तरं मम गुरोः नाम्ना, मक्कुणस्य अपि गुरुः अस्ति, गुरोः नाम्ना सः किं करोति, अहं शपथं करोमि, यदि तावत् तदा आस्वादयामि। इत्युक्ते भवती यदा पिबति रक्तं तदनन्तरमेव अहं रक्तं पिपास्यामि इति अहं शपथं करोमि इति उक्तवान्। एवं तयोः परस्परं वदतोः सः राजा तच्छयनमासाद्य प्रसुप्तः।
एवं द्वयोः वार्तालापः चलति। तस्मिन् समये तत्र राजा आगतवान्। एवं तयोः परस्परं वदतोः तयोः तत्र एवं द्वयोः सम्भाषणं चलति सप्तमी सति सप्तमी तस्मिन् काले सः राजा तच्छयनम् आसाद्य तस्य पर्यङ्कमस्ति शय्या अस्ति तत्र आगत्य सः प्रसुप्तः तत्र शयनं कृतवान्। सः तत्र आगत्य सुप्तवान् शय्यायां सुप्तवान्। अथ असौ इदानीमेव कथायाः ट्विस्ट् भवति। अथ असौ किं जातं तत्र अथ असौ मक्कुणः जिह्वा लौल्यप्रकृष्ट औत्सुक्यात् जाग्रतमपि तं महीपतिम् अदशत्। सः किं कृतवान्? तस्य कंट्रोल् न अभवत्, जिह्वायाः कंट्रोल् न अभवत्। राजा न निद्रितवान्, निद्राणवान्। राजा आगत्य शयनं कर्तुं तत्र सः आगतवान् अस्ति, केवलं शय्यायाम् अस्ति, सः न निद्रितः। परन्तु एतस्य जिह्वालौल्यं नाम किमस्ति? जिह्वालौल्यं नाम एवं तस्य जिह्वायाः चाञ्चल्यम् इति, तदा चपलता कारणेन सः मत्कुणः अत्यधिक औत्सुक्यवशात् किं कृतवान्? जिह्वालौल्य प्रकृष्ट उत्सुकतया किं कृतवान्? जाग्रतमपि तं महीपतिम् अदशत्। सः महीपति जाग्रतः आसीत्, जाग्रतमपि महीपतिम् अदशत्। सः न निद्रावशम् उपगतः, तस्मै एषः दंशनं कृतवान्। कः? मक्कुणः। तत्र किमस्ति? कारणं तस्य स्वभावस्य अतिक्रमणं कर्तुं न शक्यते। तदेव वदति, अथवा साधु इदम् उच्यते। किमुच्यते? स्वभावोनोपदेशेन। पश्यतु, अत्र एकं सुभाषितमस्ति। स्वभावोनोपदेशेन शक्यते कर्तुमन्यथा सुतप्तमपि पानीयं पुनर्गच्छति शीतताम्। एकं सुभाषितमस्ति। पश्यतु, स्वभावोनोपदेशेन, कस्यचित् स्वभावः जातः खलु, तद् उपदेशेन अन्यथा कर्तुं न शक्यते, कष्टं भवति। स्वभावः जातः तथैव तिष्ठति, तद् परिवर्तनं नाम असाध्यं कार्यं, दुष्करं कार्यं। स्वभावोनोपदेशेन शक्यते कर्तुमन्यथा, अन्यथा कर्तुं न शक्यते उपदेशेन। सुतप्तमपि पानीयं, पानीयं वयं बहु उष्णं कुर्मः, तदनन्तरमपि पुनर्गच्छति शीतताम्। किञ्चित् कालं स्थापयति, किं भवति? तत् पूर्वम् अवस्थां प्राप्नोति, शीतत्वं प्राप्नोति। यदा कियदपि उष्णं कृत्वा स्थापयतु, किञ्चित् कालानन्तरं जलं किं करोति? जलस्य किं भवति? शीतं भवति जलं। स्वभावोनादि नोपदेशेन इति। यदि स्यात् शीतलो वह्निः शीतांशुर्दहनात्मकः न स्वभावोऽत्रमर्त्यानां शक्यते कर्तुमन्यथा। किञ्चित् सुपर्लेटिव् डिग्री मध्ये एषः वदति, कदाचित् अग्निः किं भवति? वह्निः स्यात् शीतलः, कदाचित् वह्निः तस्य उष्णगुणत्वं त्यक्त्वा सः कदाचित् शीतलः भवितुम् अर्हति। शीतांशुः दहनात्मकः अपि भवितुम् अर्हति। शीतांशुः चन्द्रः, चन्द्रस्य शैत्यमस्ति। शीतांशुः चन्द्रः कदाचित् स्वभावम् आह्लादकत्वं परित्यज्य दहनात्मकः अपि भवितुम् अर्हति। यदि स्यात् शीतलो वह्निः, शीतांशुः दहनात्मकः, चन्द्रः कदाचित् उष्णः अपि भवितुम् अर्हति, परन्तु न स्वभावोऽत्रमर्त्यानां शक्यते कर्तुमन्यथा। मानवानां स्वभावः अस्ति खलु, तत् परिवर्तनं कर्तुं न शक्यते। कदाचित् अग्निः शीतलत्वं प्राप्नुयात्, चन्द्रः उष्णतां प्राप्नुयात्, तथापि मनुष्याणां स्वभावं परिवर्तनं कर्तुं न शक्यते। न स्वभावोऽत्रमर्त्यानां शक्यते कर्तुमन्यथा इति। तर्हि एतदुक्त्वा सः इदानीं तत्र एकं साधु एतदुक्तं, स्वभावोनोपदेशेन शक्यते कर्तुमन्यथा सुतप्तमपि पानीयं पुनर्गच्छति शीतताम्। यदि स्यात् शीतलो वह्निः शीतांशुर्दहनात्मकः न स्वभावोऽत्रमर्त्यानां
शक्यते कर्तुम् अन्यथा। इदानीं किम् अभवत्? तत्र सः येषां सूच्या विद्धः इव व्रणितः इव सः किं भवति? सूच्याः अग्रभागेन विद्धः इव। तदेव अथ असौ महीपतिः सूच्यग्रविद्धः इव तच्छयनं त्यक्त्वा तत्क्षणादेव उत्थितः। तस्मिन् क्षणे तस्य दंशनम् अभवत् मत्कुणस्य अग्निमुखस्य। तस्मिन्नेव क्षणे एषः उत्थितः सूच्यग्रविद्धः इव। यदा तस्य सूच्या विद्धः इव व्रणितः इव तच्छयनं त्यक्त्वा तत्क्षणादेव उत्थितः। प्राह जनान्, तस्य सेवकाः सन्ति, तान् उक्तवान्, अहो अहो ज्ञायताम् अत्र प्रच्छादनपटे मत्कुणो यूका वा नूनं तिष्ठति। भवन्तः शीघ्रं तत्र मम आच्छादनमस्ति, तत्र वस्त्रमस्ति, तत्र पश्यतु, निश्चयेन तत्र एकः मक्कुणः वा यूका वा नूनं तिष्ठति, येन अहं दष्टः। अर्थात् भवन्तः येन एतत् मक्कुणो वा यूको वा किमपि अस्ति अत्र, शीघ्रं पश्यतु, तेन अहं दंष्टः इति उक्तवान्। अथ ये कञ्चुकिनः, तत्र ये कञ्चुकिनः भवन्ति ते तत्र स्थिताः, ते सत्वरं प्रच्छादनपटं गृहीत्वा सूक्ष्मदृष्ट्या वीक्षां चक्रुः। ते सर्वे किं कृतवन्तः? ते तत्र प्रच्छादनपटे तत्र ते आगत्य तत्र स्थिताः, सत्वरं प्रच्छादनपटं गृहीत्वा सूक्ष्मदृष्ट्या वीक्षां चक्रुः। ते सर्वे तत्र दृष्टवन्तः तत्र किमस्ति इति। अत्रान्तरे स मत्कुणः चापल्या खट्वान्तं प्रविष्टः। सः किं कृतवान्? मत्कुणः एवं कृतवान्। सः चापल्यात् कुत्र गतवान्? झटिति एव तत्र मत्कुणः मञ्चस्य अन्तर्भागं प्रविष्टवान्। मञ्चस्य खट्वा इति मञ्चः, मञ्चस्य अन्तं प्रविष्टः, मञ्चस्य अन्तर्भागं प्रविष्टः। सा मन्दविसर्पिण्यपि वस्त्रसन्ध्यन्तर्गता तैः दृष्टा। इदानीं कञ्चुकिनः कं दृष्टवन्तः? मन्दविसर्पिणीं दृष्टवन्तः। मन्दविसर्पिणी अपि वस्त्रसन्ध्य अन्तर्गता, वस्त्राणां पुटः अस्ति तस्य अन्तः वस्त्रस्य सन्धि मध्ये स्थिता आसीत्। सा तेषां पुरतः दृष्टा, व्यापातिता च। मन्दसर्पिणीं ममार। मन्दसर्पिणी इदानीं मृता, तस्याः मारणं कृतवन्तः कञ्चुकिनः। अतोऽहं ब्रवीमि किं न हि अविज्ञातशीलस्य प्रदातव्यप्रतिश्रयः मत्कुणस्य च दोषेण हता मन्दविसर्पिणी इति। तेन अहं वदामि, यस्य स्वभावं वयं सम्यक् न जानीमः, अविज्ञातशीलस्य किं न करणीयं? प्रतिश्रयः न प्रदातव्यः। अरे, यस्य स्वभावं वयं सम्यक् न जानीमः तस्मै आश्रयः न देयः इति तस्मात् अहम् उक्तवान्। यदा मन्दसर्पिणी अग्निमुखाय आश्रयं दत्तवती, परन्तु स्वयं सा व्यापातिता। इदानीम् इति एषा कथा। एवं ज्ञात्वा त्वया एषः वध्यः। इदानीं सञ्जीवकः पिङ्गलकम् उपदिशति। एतत् ज्ञात्वा इदानीं भवान् एवं ज्ञात्वा त्वया भवता किं करणीयम्? एषः वध्यः। कः वध्यः? सञ्जीवकः वध्यः। सञ्जीवकस्य मारणं करणीयम् इदानीं भवता, नो चेत् त्वां व्यापातयिष्यति, अन्यथा सः भवन्तं व्यापातयिष्यति इति उक्तवान्। उक्तं च किम् उक्तमस्ति तत्र? उक्तं च किं? त्यक्ताश्चाभ्यन्तरायेन बाह्याश्चाभ्यन्तरीकृताः स एव मृत्युमाप्नोति मूर्खश्चण्डरवो यथा इति। तत्र किमस्ति? त्यक्ताश्चाभ्यन्तरायेन बाह्याश्चाभ्यन्तरीकृताः स एव मृत्युमाप्नोति मूर्खश्चण्डरवो यथा इति। तत्र वदति एवमस्ति, तत्र एवमस्ति, यः त्यक्ताश्च अभ्यन्तरायेन, यः आभ्यन्तरान् त्यजति, आभ्यन्तरान् त्यजति इत्युक्ते यः स्वबान्धवान् दूरीकरोति, बाह्यान् बान्धवान् समीपे स्थापयति,
त्यक्ताः च अभ्यन्तराः येन येन अभ्यन्तराः त्यक्ताः अर्थात स्वकीयजनान् ये त्यक्तवन्तः यः त्यक्तवान् बाह्याश्च अभ्यन्तरीकृताः बाह्यान् जनान् बाह्यान् बान्धवान् समीपे स्थापयति सः मूर्खः स एव मृत्युमाप्नोति सः निश्चयेन सः मृत्युं प्राप्नोति समीपे स्थापयति सः मूर्खः निश्चयेन मृत्युं प्राप्नोति कथमिव मूर्खश्चण्डरवो यथा इति मूर्खः चण्डरवः इव मूर्खः चण्डरवः इव चण्डरवो नाम कश्चन शृगालः मूर्खः अस्ति सः यदा चण्डरवः मूर्ख चण्डरवः इव सः मरणं प्राप्नोति इति यथा यथा मूर्खः चण्डरवः यदा मरणं प्राप्तवान् तद्वत् एषः अपि मरणं प्राप्नोति कः यः अभ्यन्तराः त्यक्ताः अनन्तरं बाह्याश्च अभ्यन्तरीकृताः स एव मृत्युमाप्नोति मूर्खश्चण्डरवो यथा इति तर्हि कथम् इति इदानीं सः पिङ्गलकः पृष्टवान् कथम् एतत् किं कथा तत् कथम् इति दमनकः वदति सो अब्रवीत् किं वदति इदानीम् इतः अग्रिमा एका कथा चण्डरव शृगालकथा इति अस्ति चण्डरव शृगालकथा इति अस्ति तत्र कश्चन एवं कथां पश्यामः एवं चण्डरव शृगालकथा कस्मिंश्चित् वनप्रदेशे चण्डरवो नाम शृगालः प्रतिवसति स्म एकः शृगालः तस्य नाम अस्ति चण्डरवः चण्डरवः इति तस्य नाम कस्मिंश्चित् वनप्रदेशे सः प्रतिवसति स्म स कदाचित् क्षुधाविष्टः जिह्वालौल्यात् नगरान्तरे अनुप्रविष्टः तस्य वासस्थानमस्ति वनं परन्तु जिह्वालौल्यात् इति किञ्चित् इतोपि किमपि खादितुं जिह्वाचापल्यात् क्षुधाविष्टः किञ्चित् बुभुक्षितः सः बुभुक्षापीडितः जिह्वाचापल्यात् नगरान्तरे अनुप्रविष्टः अर्थात् अन्विष्य नगरान्तरे नगरमध्यं प्रविष्टवान् सः नगरमध्यम् आगतवान् अनुप्रविष्टः इति सः प्राप्तवान् इति तत्र नगरमध्यं प्रविष्टवान् अथ तं नगरवासिनः सारमेयाः अवलोक्य सर्वतः किं कृतवन्तः शब्दायमानाः परिधाव्य तीक्ष्णदंष्ट्राग्रैः भक्षितुम् आरब्धाः तत्र किमस्ति तत्र नगरवासिनः अथ तं नगरवासिनः सारमेयाः इति शुनकाः तत्र नगरवासिनः शुनकाः एषः तु शृगालः अस्ति नगरे के भवन्ति नगरे तु शुनकाः भवन्ति नगरवासिनः शुनकाः एतम् अवलोक्य सर्वतः शब्दायमानः अर्थात् भक्षणं कृत्वा भषित्वा तत्र किं कृतवन्तः नगरस्थाः तं दृष्ट्वा भषन्तः धावयन्तः च किं भवति परिधाव्य धावयन्तः च तीक्ष्णदंष्ट्राग्रैः नगरस्थाः सारमेयाः शुनकाः ते किं कृतवन्तः तेषां तीक्ष्णदंष्ट्रया किं दंष्ट्राग्रैः भक्षितुम् आरब्धाः अर्थात् एतं दंष्टुं भक्षितुं नाम अत्र दंष्टुम् आरब्धवन्तः तीक्ष्णैः दन्तैः दंष्टुम् आरब्धवन्तः सोऽपि तैः किं कृतवन्तः सोऽपि तैः भक्ष्यमाणः प्राणभयात् प्रत्यासन्नः रजकगृहं प्रविष्टः धावितवान् सः अर्थात् एतेषां यदा नगरस्थाः शुनकाः तं शृगालं भषन्तः आसन् तैः पीड्यमानः सः किं कृतवान् प्राणभयात् भक्ष्यमाणाः प्राणभयात् प्रत्यासन्नः धावन् सः किं कृतवान् कस्यचित् रचकस्य गृहं प्रविष्टवान्
तदेव प्रत्यासन्न तत्र एवमस्ति भक्षमाणः प्राणभयात् प्रत्यासन्न रचकगृहं प्रविष्टः समीपस्थं प्रत्यासन्न इति समीपे दृष्टं कस्यचित् रचकस्य गृहं प्रविष्टवान् इति अर्थः प्रत्यासन्नम् इति समीपे स्थितम् इति यत्र गवित्वा रचकस्य गृहे किम् आसीत् तत्र च नीलीरसपरिपूर्णं महाभाण्डं सज्जीकृतम् आसीत् यदा वयं जानीमः यदा यदा वस्त्राणां नीले स्थापयति यदा उजाला इत्यादिकं भवति तत्र स्थापयति तदर्थं रचकस्य गृहे सम्यक् एक बृहत् भाण्डे सम्यक् नीलवर्णं स्थापितम् आसीत् जले मिश्रितं स्थापितम् आसीत् तत्र च नीलीरसपरिपूर्णं वस्त्रेषु योजयितुं महाभाण्डे नीलरसं सज्जीकृतवान् आसीत् तत्र सारमेयैः आक्रान्तः भाण्डमध्ये पतितः एषः शृगालः धावित्वा आगत्य तस्मिन् भाण्डे पतितवान् तस्मिन् पात्रे यत्र नीलरसं स्थापितमस्ति तस्मिन् पात्रे भाण्डमध्ये पतितः अथ सारमेयैः आक्रान्तः भाण्डमध्ये पतितः किं भवति तत्र अथ यावत् निष्क्रान्तः तावत् नीलवर्णः सञ्जातः इदानीं बहिरागतः शृगालः तस्य वर्णः इदानीं नीलवर्णः जातः तर्हि परं तत्र जले नीलरसे पतितः इति कृत्वा तस्य इदानीं वर्णः नीलवर्णः तत्र अथ यावत् निष्क्रान्तः तावत् नीलवर्णः सञ्जातः तत्र अपरे सारमेयाः तं शृगालम् अजानन्तः यथाभीष्टदिशं जग्मुः इदानीं किं जातम् एषः तस्य किं जातमस्ति इत्युक्ते शुनकैः आक्रान्तः शृगालः तस्मिन् नीलरसपूर्णे महाभाण्डे पतितवान् सः भाण्डात् निष्क्रान्तः तदा तस्य शरीरं पूर्णतः नीलवर्णम् अभवत् शुनकाः तं दृष्ट्वा अपि अयं शृगालः इति अजानन्तः स्व अभिलषितां दिशम् अगच्छन् अर्थात् तेन ज्ञातवन्तः एषः शृगालः अस्ति इति कारणं एतस्य वर्णपरिवर्तनम् अभवत् सारमेयाः कस्य प्रतीक्षां कुर्वन्तः आसन् पुरातनशृगालस्य परन्तु यः बहिरागतवान् सः तु नीलवर्णः आसीत् तं दृष्ट्वा शुनकाः किं कृतवन्तः शुनकाः यावत् निष्क्रान्तः तावत् नीलवर्णः सञ्जातः तत्र अपरे सारमेयाः तं शृगालम् अजानन्तः ते न ज्ञातवन्तः एषः कः इति यदा अभीष्टां दिशं जग्मुः तत्र ते तत्र यथेष्टं तेषाम् अभीष्टदिशं जग्मुः गतवन्तः चण्डरवोऽपि दूरतरं प्रदेशम् आसाद्य काननाभिमुखं प्रतस्ते इदानीं चण्डरवः किं कृतवान् अपि ततः सुदूरस्थं प्रदेशं प्राप्य अरण्याभिमुखं गतवान् अर्थात् तस्य यत्र तस्य निवासस्थानमस्ति काननं वनं तं प्रदेशं प्रति सः इदानीं गतवान् तदनन्तरं किं जातम् इति पश्यामः न च नीलवर्णेन तत्र यदा चण्डरवोऽपि दूरतरं प्रदेशम् आसाद्य काननाभिमुखं प्रतस्ते न च नीलवर्णेन कदाचित् निजरङ्गस्त्यजते अर्थात् किं जातम् इदानीं नीलवर्णः कदापि स्वीयं वर्णं न त्यजति अर्थात् नीलवर्णः तु यदा एकवारम् अभवत् तद् तस्य शरीरे पूर्णतया तत् शरीरे अभवत् स्थिररूपेण नीलवर्णः न च नीलवर्णेन कदाचित् निजरङ्गं न त्यजते तद् न त्यजति नीलवर्णः कदापि स्ववर्णं न त्यजति इति अस्ति तद् नीलवर्णस्य स्वभावः तदेव न च नीलवर्णेन कदाचित् निजरङ्गः त्यजति इति उक्तं च वज्रलेपस्य मूर्खस्य नारीणां कर्कटस्य च एको ग्रहस्तु मीनानां नीली मध्यपयोरपि इति अस्ति तत्र एवमस्ति स्वभावं न त्यजति इति अर्थात् उक्तमस्ति यद् वज्रलेपः इति सिमेण्टिङ्ग् वज्रलेपः इति यद् सिमेण्ट् इत्यादिकं स्थापयितुं तस्य वज्रलेपः इत्युच्यते यदा वयं गृहे
गृहे वयं प्लास्टरिङ्ग् इत्यादिकं वदति खलु, तस्य नाम वज्रलेपः इत्युच्यते। वज्रलेपः, अनन्तरं मूर्खः, परन्तु मम अभिप्रायः नास्ति, पञ्चतन्त्रकारस्य अभिप्रायः, महिला, अनन्तरं कर्कटकः, अनन्तरं मीनः, अनन्तरं नीलवर्णः, अनन्तरं मद्यपः। महिला इति अहं बुद्ध्या उक्तवान्, मम छात्रेषु अधिकाः महिलाः सन्ति। अत्र वज्रलेपः, तेन एतद् मम पक्षः नास्ति, विष्णुशर्मणः पक्षः। वज्रलेपः, मूर्खः, महिला, कर्कटकः, मीनः, नीलवर्णः, मद्यपः, एते सकृत् गृह्णन्ति चेत् कदापि न परित्यजन्ति इति। एकवारं गृह्णन्ति पुनः कदापि न त्यजन्ति इति तत्र एवं सः एवम् उक्तवान्। तदेव वज्रलेपस्य मूर्खस्य नारीणां कर्कटस्य च एको ग्रहस्तु एकवारं गृह्णाति तर्हि पुनः तन्न त्यजति। मीनानां नीली मद्यपयोरिव। मद्यपः अपि एवं भवति, यदि एकवारं कश्चन मद्यपः मिलति तर्हि सः न त्यजति पुनः, सः बडबड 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 एवमेव वदन् तिष्ठति, सः कदापि न त्यजति। अन्यत् एवमेवं भवति। कर्कटः इति भवन्तः जानन्ति, तदेकवारं गृह्णाति न त्यजति। अस्तु नाम, तर्हि इदानीं किं, नीलवर्णः अपि एवमस्ति, एकवारं भवति तन्न गच्छति। अथ तं हर गळ गरळतमाल समप्रभम अपूर्वं सत्वम् अवलोक्य सर्वे सिंह व्याघ्र द्वीपि वृक वानर प्रभृतयः अरण्यनिवासिनः भयव्याकुलचित्ताः समन्तात् पलायनक्रियां कुर्वन्ति। इदानीं किमस्ति, अथ तं हरगल, यदा हरगळगरळतं तमम् इति, इदानीं कथमस्ति सः, तस्य स्थितिः नाम, यदा यदा शिवस्य गले यदा भवति खलु नीलवर्णः, यदा ईश्वरस्य कण्ठे यद् विषमस्ति तस्य तमालस्य च कान्त्या युक्तः अभवदेशः, अर्थात् चण्डरवस्य शरीरात् नीलवर्णः न अपगतः। अथ अधुना सः ईश्वरस्य कण्ठे यद् विषमस्ति तस्य तमालस्य च कान्त्या युक्तः अभवत्। तमालवृक्षस्य, नीलवर्णस्य तमालवृक्षस्य समप्रभं तत्र वर्णः जातः तस्य। तत्सत्त्वम् अवलोक्य एतस्य शरीरं दृष्ट्वा तदाभूतम् अदृष्टभूतम् अदृष्टपूर्वं गाढनीलवर्णं तं शृगालं दृष्ट्वा किं जातम्, तत्र अन्ये जन्तवः सन्ति, प्राणिनः, सिंहः, व्याघ्रः, हस्तिद्वीपी, अनन्तरं किं किमस्ति तत्र सिंहः, व्याघ्रः, चित्रकः इत्यादि इत्यादि ये भवन्ति तत्र, व्याघ्रद्वीपी, वृक, वानर प्रभृतयः अरण्यनिवासिनः भयव्याकुलचित्ताः, ते सर्वे भयम् अनुभूतवन्तः। अरे एष विचित्र सत्त्वमिव दृश्यते, एतं दृष्ट्वा ते भीताः जाताः, ते पलायनक्रियां कुर्वन्ति, ते स्वयं पलायनं कृतवन्तः। कथयन्ति च, अरे न ज्ञायते अस्य कीदृग्विचेष्टितं पौरुषं च तद्दूरतरं गच्छामः। अरे एष प्राणिविशेषः कीदृशः अस्ति इति वयं न जानीमः, तदपेक्षया वयं दूरं गच्छामः, एतस्य पौरुषं कियदस्ति इति वयं न जानीमः, तेन वयं दूरं गच्छामः इति सः वदति। तर्हि सः उक्तं च न यस्य चेष्टितं विद्यात् न कुलं न पराक्रमं न तस्य विश्वसेत् प्राज्ञः यदि चेत् श्रियमात्मनः। तत्रापि एकं सुभाषितं वदति, किमस्ति, न यस्य चेष्टितं विद्यात्, अरे यस्य चेष्टितं, यः आत्मनः उन्नतिम् इच्छति तेन तस्मिन् विश्वासः न करणीयः। कस्य, यस्य व्यवहारः कीदृशः इति न ज्ञायते, यस्य चेष्टितं न विद्यात् न कुलं न पराक्रमम्, यस्य व्यवहारः कीदृशः इति न ज्ञायते, यस्य शिक्षणं कुलं पराक्रमः वा न ज्ञायते, प्राज्ञः यः आत्मनः उन्नतिम् इच्छति तेन तस्मिन् विश्वासः न करणीयः। तदेव तत्र उच्यते, न यस्य चेष्टितं विद्यात् न कुलं न पराक्रमं न तस्य विश्वसे प्राज्ञः, न तस्य विश्वसे प्राज्ञः यदि इच्छेत् श्रियम् आत्मनः,
यदि आत्मनः श्रियम् इच्छति यः प्राज्ञः सः तस्मिन् न विश्वसितव्यम् इति वदति। चण्डरवोऽपि तान् भयव्याकुलितान् विज्ञाय इदमाह। इदानीं चण्डरवः ज्ञातवान् एते भयभीताः जाताः। तर्हि सः उक्तवान्, भो भो श्वापदा, ये जन्तवः किं यूयं मां दृष्ट्वैव सन्त्रस्ताः व्रजत? किं भवन्तः सर्वे मां दृष्ट्वा इदानीं किमर्थं भीताः जाताः? एवं किमर्थं दूरे स्थितवन्तः? किं यूयं मां दृष्ट्वैव सन्त्रस्ताः व्रजत? तन्न भेतव्यं। मयि भयं न अनुभोक्तव्यं। मयि भयस्य अहं ब्रह्मणा अद्य स्वयमेव सृष्ट्वा अभिहितः। अरे अहं कीदृशः? अहमेवमस्मि। अहं ब्रह्मणा अद्य स्वयमेव सृष्ट्वा, ब्रह्मणा स्वयं मम सृष्टिं चकार। अनन्तरं किमुक्तः? यश्वापदानां मध्ये कदाचित् राजा नास्ति, कश्चित् राजा नास्ति, तत्त्वं मया अद्य सर्वश्वापदप्रभुत्वे अभिषिक्तः कगुद्रुमामिथः ततः गत्वा क्षितितले तान् सर्वान् परिपालय इति। इदानीं किमस्ति? भवन्तः भीताः मा भवन्तु। मम ब्रह्मा अद्य एव मम सृष्टिं कृतवान्। किम् उक्तवान्? इदानीं मृगाणां मध्ये कोऽपि राजा नास्ति, श्वापदानां मध्ये कश्चित् राजा नास्ति। तद् त्वं मया अद्य सर्वश्वापद प्रभुत्वे अभिषिक्तः। इदानीम् अद्य भवन्तमहम् इदानीं सर्वश्वापदानां जन्तूनां प्रभुत्वे अभिषिक्तः कगुद्रुमाभिधः। भवतः नाम कगुद्रुमः इति नामकरणमपि कृतमस्ति ब्रह्मणा इति। भवान् किं करोतु इति उक्तवान् ब्रह्मा। ततो गत्वा क्षितितलं गत्वा तान् सर्वान् परिपालय इति। यशः एवं कथयति। किं कथयति? ब्रह्मणा स्वयं सृष्टः अहं, मम नाम कगुद्रुमः इति, वनं गत्वा तत्र राज्यं करोतु इति माम् अत्र प्रेषितः इति। ततोऽहम् अत्र आगतः। तावन् मम छत्रछायायां सर्वैरेव श्वापदैः वर्तितव्यम्। इदानीं मम छत्रछायायाम् अर्थात् मम राज्ये इदानीं किं करणीयं? भवन्तः सर्वैः मृगैः मम आधिपत्ये भवितव्यम्। अहं कगुद्रुमः नाम राजा त्रैलोक्येऽपि सञ्जातः। कगुद्रुमः नाम अहं त्रिषु लोकेषु अपि मृगाणां राजा सञ्जातः अस्मि। तच्छ्रुत्वा सिंह व्याघ्र पुरसराः श्वापताः किं तस्मिन् प्रभो समादिश इति वदन्तं तं परिबभ्रुः। एतत् श्रुत्वा तत्र एवं सर्वे तत्र आगताः। ते सर्वे तत्र आगताः। तेन सर्वे मिलित्वा उक्तवन्तः, ए भवान् स्वामिन् प्रभो अस्मान् आदिशतु इति वदन्तः तं परिवार्य स्थिताः। तस्य समीपम् आगत्य सर्वे स्थितवन्तः। तं परितः सर्वे स्थितवन्तः जन्तवः भीताः भूत्वा। एषः एकैकस्मै एकैकं दायित्वं दत्तवान्। अथ तेन सिंहस्य अमात्यपदवी प्रदत्ता। तत्र किं दत्तमेवं? सिंहः अमात्यः जातः। तस्य व्याघ्रस्य शय्यापालत्वं। व्याघ्राय किं दायित्वं? तस्य शय्या सर्वं सज्जीकरणम् इत्यादि तत्र तस्य हास्पिटालिटी शय्यापालत्वम् इति तत्र अस्ति। तत्र किं तदस्ति। तदनन्तरं किमस्ति? द्वीपिनः ताम्बूलाधिकारः। ये द्वीपिनः गजाः भवन्ति ते ताम्बूलकरङ्कवाकाः। ताम्बूलादिकं दातुं तस्य कार्यं। वृकस्य द्वारपालकत्वं। वृकाय किं दायित्वं दत्तं? द्वारपालकत्वं। ये च आत्मीयाः शृगालाः तैः सह आलापमात्रमपि न करोति। यथा तस्य वंशजाः शृगालाः भवन्ति, तत्र शृगालैः सह वार्तालापमेव न करोति। सः आत्मीयाः भवन्ति ते शृगालाः स्वीयाः, तैः सह आलापमात्रमपि न करोति। शृगालाः सर्वेपि अर्धचन्द्रं दत्त्वा निस्सारिताः। अर्धचन्द्रं दत्त्वा इति लाटमार्ना, अर्धचन्द्रं दत्त्वा इति एक चपेटिकां दत्त्वा यदि कोऽपि शृगालः पार्श्वम् आगच्छति
तर्हि किं करोति एकां चपेटिकां ददाति दूरं प्रेषयति कोऽपि समीपम् आगन्तुमपि न अङ्गीकरोति अर्धचन्द्रं दत्वा इत्युक्ते चपेटिकां दत्वा इति अर्थः तर्हि एवं सर्वेपि अर्धचन्द्रं दत्वा निस्सारिताः इति स्वीयाः निस्सारिताः अन्यान् इदानीं समीपं स्थापितवान् एषः मूलतः स एव आशयः आसीत् स्वीयान् यः त्यजति अनन्तरं बाह्यान् अभ्यन्तरीकृताः तस्य मृत्युः निश्चिता इति अस्ति खलु कथायाः सारः इदानीं शृगालः किं करोति शृगालः अन्यान् शृगालान् दूरे स्थापयति अनन्तरम् अन्यान् बाह्यान् इदानीम् अभ्यन्तरीकृतः एवं तस्य किं वदति काले कदाचित् तेन सभागतेन दूरदेशे शब्दायमानस्य शृगाल न एवं तस्य राजक्रियायां वर्तमानस्य ते सिंहादयः मृगान् व्यापाद्य तत्पुरतः प्रक्षिपन्ति इदानीं राज्यक्रियायां वर्तमानस्य ते सिंहादयः किं कुर्वन्ति मृगान् व्यापाद्य तस्य पुरतः आहारादिकं स्थापयति सोऽपि प्रभुधर्मेण सर्वेषां प्रविभज्य तान् प्रयच्छति मृगया इत्यादिकं कृत्वा मांसादिकम् आनयति पुरतः स्थापयति एषः अपि किं करोति एषः अपि सम्यक् सर्वेषां प्रविभज्य तान् प्रयच्छति सर्वेभ्यः ददाति इदानीम् एवमेव चलति शृगालः इदानीं राजा एवं गच्छति काले कदाचित् तेन सभागतेन दूरदेशे शब्दायमानस्य शृगालवृन्तस्य कोलाहलः अश्रावि एकदिनम् एवं जातम् एवं गच्छति काले कदाचित् तेन सभागतेन एवं कदाचित् ककुद्रुमः सभायाम् आगतवान् आसीत् सभायाम् उपविष्टः आसीत् दूरदेशे शब्दायमानस्य शृगालवृन्तस्य कोलाहलः अश्रावि दूरे शृगालवृन्दः आसीत् ते शब्दकोलाहलं कुर्वन्ति स्म तेषां शब्दं श्रुतवान् एषः तं शब्दं श्रुत्वा पुलकिततनुः एतस्य महान् आनन्दः जातः कारणं शृगालः एषः अन्येषां शृगालानां ध्वनिं श्रुत्वा एषः पुलकितगात्रः जातः एतस्य रोमाञ्चः जातः पुलकिततनुः आनन्दाश्रुपरिपूर्णनयनः उत्थाय तारस्वरेण विरोधुम् आरब्धवान् शृगालः किं करोति उच्चैः ध्वनिं करोति एषः एतत् श्रुत्वा क्षणमेकं सः विस्मृतवान् सः इदानीं मृगाणां राजा अस्ति सर्वं विस्मृतवान् तस्य शृगालगुणः अस्ति खलु शृगालगुणं स्वीकृत्य सः किं कृतवान् तारस्वरेण तस्य नेत्रे आनन्दाश्रुपरिपूर्णनयनः किम् अभवत् उत्थाय तारस्वरेण अत्यन्त उच्चस्वरेण सः किं कृतवान् विरामं कर्तुम् आरब्धवान् विरोधुम् आरब्धवान् विरामं नाम शृगालः यद् उच्चैः यद् ध्वनिं करोति खलु शृगालध्वनिः भवति तस्य अस्ति विरावः इत्युच्यते विरावः नाम शृगालः उच्चैः कूजति इति वा तद् विरावति तदा ध्वनिः भवति विरोधुम् आरब्धवान् एतत् श्रुत्वा किं जातम् अथ ते सिंहादयः तं सारस्वरम् आकर्ण्य शृगालोऽयमिति मत्वा किं कृतवन्तः सलज्जम् अधोमुखाः क्षणमेकं स्थित्वा मितः प्रोचुः अरे ते ज्ञातवन्तः इदानीं सिंहादयः तस्य तारस्वरम् आकर्ण्य अयं शृगालः इति मत्वा इदानीं पर्यन्तम् एतस्य पूजां कृतवन्तः इति सलज्जं बहु लज्जा जाता अधोमुखाः क्षणमेकं स्थित्वा परस्परं ते उक्तवन्तः ए भो किं जातम् इदानीम् एवं परस्परं ते उक्त भो वाहिता वयम् अनेन क्षुद्रशृगालेन इति क्षुद्रशृगालेन भो अनेन क्षुद्रेण शृगालेन वयं वाहिताः इति वञ्चिताः तद्वध्यतामिति एनं मारय इति उक्तवन्तः सोऽपि तदाकर्ण्य पलायितुमिच्छन् तत्र स्थाने एव सिंहादिभिः खण्डशः कृतो मृतश्च अर्थात् एतत् श्रुत्वा एतत् दृष्ट्वा किं कृतवन्तः तत्र एते सर्वे पलायितुमिच्छातः तस्य किम् इच्छन्तं तं तत्रैव स्थाने एव सिंहादिभिः खण्डशः कृतः एवं खण्डं कृत्वा मारितवन्तः तस्मै कस्मै एते सर्वे मिलित्वा
शृगालं मारितवन्तः, खण्डः मारितवन्तः। तर्हि सिंहादिभिः खण्डशः कृतः मृतश्च। एवं एवं चण्डाल एवं चण्डरव शृगालः एवमेव मारितः तत्र अन्यैः जन्तुभिः। तत्र एवमस्ति। तदेव अतोऽहं ब्रवीमि त्यक्ताश्चाभ्यन्तरा येन। तदा तां कथां सः तत् श्लोकं स्मारयति किं त्यक्ताश्चाभ्यन्तरा येन बाह्याश्चाभ्यन्तरीकृताः स एव मृत्युमाप्नोति मूर्खश्चण्डरवो यथा इति। अतोऽहं ब्रवीमि यदा किमस्ति अभ्यन्तराः यः अभ्यन्तरान् त्यजति अनन्तरं बाह्यान् आभ्यन्तरीकृतान् करोति तस्य मरणं तु निश्चितमेव अस्ति इति सः एतां कथाम् उक्त्वा तस्मादेव अहं वदामि भवान् सञ्जीवकं मारयतु, सः बाह्यः, तं भवान् अन्तः न करोतु इति सः कथयति। कः कथयति? पिङ्गलकः दमनकः पिङ्गलकं प्रवीति। एतावदेव अद्य एषा कथा। अग्रिम एतयोः द्वयोः पुनः अग्रे संवादः अस्ति। कयोः द्वयोः पिङ्गलक दमनकयोः अग्रे संवादः अस्ति, किञ्चित् अधिकमस्ति तत् संवादः। तदनन्तरम् उष्ट्रकागादिकथा इति कथा भवति अग्रे। एतावदेव अद्यतनवर्गस्य विषयः इति शम्। धन्यवादः महोदय। बहु उत्तमा अद्यतना कथा अस्ति। वस्तुतः बहु अस्माकं कृते बहु लाभः भवति अस्याः कथायाः। अस्याः कथायाः यत् यत् वयं श्रवणं कुर्मः तावत् अस्मासु अपि बहु परिवर्तनं भवति। तर्हि इदानीम् अहं नेहां प्रार्थये कृपया प्रार्थनया वर्गस्य आरम्भं करोतु, क्षम्यतां विरामं करोतु इति नेहा। आरम्भः सर्वदा एव भवेत् इति भासते मनसि। वदामि वा? शान्तिः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। हरिः ओम्। धन्यवादः। अस्तु, तर्हि वयं पुनः अग्रिमसप्ताहे मिलामः। मधुकर।